अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। स्वीय परमाणुकेन्द्रेषु आक्रमण प्रत्युत्तरे ईरान देशस्य संयुक्तराज्यामेरिकीयेषु सम्बद्धकेन्द्रेषु प्रत्याक्रमणपरा तर्जना। तत्पक्षतः उक्तं गम्भीरपरिणामाः साम्प्रतं सोढव्याः। अपरत्र इस्राएल देशस्य ईरान देशस्य सैन्यकेन्द्रेषु आक्रमणं जायमानमेव। ईरान इस्राएल इत्येतयोः देशयोः मध्ये संघर्षस्थितिम् अभिलक्ष्य उपवेशनानि अनुष्ठीयमानानि। संयुक्तराष्ट्रसुरक्षापरिषदि जातम् आपत्कालिकम् उपवेशनम्। IAEA इत्याख्यया संस्थया अपि अद्य आपत्कालिकम् उपवेशनम् आयोज्येत। ईरान देशस्य विदेशमन्त्री तावत् मॉस्को नगरे। ईरान संसदा स्ट्रेट ऑफ होर्मुज इत्येतस्य जलमार्गस्य पिधानपरः प्रस्तावः स्वीकृतः। तत्रत्या शीर्षसुरक्षापरा संस्था तावत् सम्बद्धम् अन्तिमनिर्णयं करिष्यति। भारतेन उक्तम् इन्धनापूर्तिं सुनिश्चेतुं पदक्षेपविशेषः सम्पाद्येत। ऑपरेशन सिंधु इत्याख्यस्य अभियानस्य अन्तर्गतम् ईरानदेशात् 11,300 भारतीयाः स्वदेशं प्रत्यानीताः। एतावता आहत्य 13,017 संख्याकाः भारतीयाः स्वदेशं प्रत्यागताः। अथ देशस्य अनेकेषु भागेषु प्रावृट्कालः समायातः। प्रायः ऋतुविज्ञान विभागेन मध्यप्रदेश गुजरात राज्यार्थम् अतिवृष्टिपरा रक्तवार्णिकी संचेतना प्रकाशिता। छत्तीसगढ़ राज्यस्य 18 जनपदेभ्यः तावत् पीतवार्णिकी संचेतना। साम्प्रतं वार्ताः विस्तृतीकृताः। स्वीय परमाणुकेन्द्रेषु आक्रमण प्रत्युत्तरे ईरान देशस्य संयुक्तराज्यामेरिकीयेषु सम्बद्धकेन्द्रेषु प्रत्याक्रमणपरा तर्जना प्रकाशिता अस्ति। तावद् ईरान देशपक्षतः उक्तं यत् संयुक्तराज्यामेरिका देशेन साम्प्रतं गम्भीरपरिणामाः सोढव्याः इति। अपरत्र इस्राएल देशस्य ईरान देशस्य सैन्यकेन्द्रेषु आक्रमणं तु जायमानमेव। ईरान इस्राएल इत्येतयोः देशयोः संघर्षस्थितिमभिलक्ष्य तावत् उपवेशनानां क्रमः समायोज्यमानः। संयुक्तराष्ट्रसुरक्षापरिषदि आपत्कालिकम् उपवेशनमपि जातम्। अथ IAEA इत्याख्यया संस्थया अपि अद्य आपत्कालिकम् उपवेशनम् आयोज्येत। ईरान देशस्य विदेशमन्त्री अपि स्थितिम् एताम् अभिलक्ष्य मॉस्को नगरे अस्ति। एशिया महाद्वीपस्य पश्चिमवर्तिनि क्षेत्रे प्रवर्तमान संघर्षपर घटनाक्रमाणां मध्ये प्रधानमन्त्री नरेन्द्र मोदी ईरान देशस्य राष्ट्रपतिना मसूद पजश्कियान इत्येतेन सह दूरभाषिकीं वार्तां साधितवान्। दूरभाषगते वार्तालापावधौ प्रधानमन्त्री मोदी वार्ताकूटनीत्योः माध्यमेन जायमानस्य संघर्षस्य समाधानाय बलं प्रदत्तवान्। अथ क्षेत्रगतायै शान्तये सुरक्षायै स्थिरतायै च सबलं प्रतिपादितवान्। इस्राएल ईरान देशयोः मध्ये जायमाने संघर्षे संयुक्तराज्यामेरिका देशस्य प्रवेशेन वैश्विकी स्थितिः चिन्ताकुला जाता। एतत्क्रमे ये संशयभावाः जागरिताः आसन् नाम ते वास्तविकधरातलं साम्प्रतं स्पृशन्ति। वस्तुतः आशङ्क्यमानमासीत् यत् ईरान देशः समग्र जगते सर्वतः महत्त्वपूर्ण तैलमार्गेषु अन्यतमस्य स्ट्रेट ऑफ होर्मुज इत्येतस्य पिधानं कर्तुं शक्नोति इति। तावत् ईरान संसदा जलमार्गस्य एतस्य पिधानपरः प्रस्तावः स्वीकृतः। तत्रत्या शीर्षसुरक्षापरा संस्था सम्बद्धम् अन्तिमनिर्णयं करिष्यति। वस्तुतः एतेन हि ईरान देशीय पदक्षेपेण तैलप्रयोक्तृ जगत् सङ्कटापन्नं भवितुं शक्नोति। यतः वैश्विक तैलवाणिज्याय स्ट्रेट ऑफ होर्मुज इत्येष मार्गः अत्यन्तं माहात्म्यं धत्ते। ईरान देशाधीनस्य एतस्य सागरीय तैलमार्गस्य माध्यमेन खातिदेशेभ्यः तैलापूर्तिः भवति। अनुमानानुसारेण विश्वस्य प्रतिशतं 60-मितम् अशोधिततैलवाणिज्यम् एतेन हि सागरीयमार्गेण जायते। यदि मार्गः एषः बाधितः अवरुद्धः वा स्यात् तदा एतदाधृतं दुष्परिणामं संयुक्तराज्यामेरिका यूरोप महाद्वीपवर्तिदेशान् समेत्य भारतम् अपि सहेत इति सबलम् अनुमीयमानम्।
ऑपरेशन सिन्धु इत्याख्यस्य अभियानस्य अन्तर्गतम् ईरानदेशात् 11,300 भारतीयाः स्वदेशं प्रत्यानीताः। एतावता आहत्य 13,1700 भारतीयाः स्वदेशं प्रत्यागताः सन्ति इति विशेषतः अवधातव्यम्। केंद्रीय गृह सहकारिता मंत्री अमित शाह नक्सलवाद प्रकरणे छत्तीसगढ़, आंध्र प्रदेश, तेलंगाना, मध्य प्रदेश, महाराष्ट्र, झारखंड, ओडिशा राज्यानाम् आरक्षि महानिदेशकैः, अतिरिक्तारक्षि महानिदेशकैः, वरिष्ठाधिकारिभिः च सह रायपुरे समीक्षोपवेशनस्य अध्यक्षतां कृतवान्। अत्रावसरे केन्द्रीय गृहमन्त्री उक्तवान् यत् विगते सार्धैकवर्षावधौ राज्यप्रशासनस्य नक्सलवादं विरुध्य जातस्य अभियानस्य विशेषतः प्रशंसा अपेक्षिता अस्ति इति। केन्द्रीय गृहमन्त्री समाश्वासितवान् यत् 26-2000 मार्चमासस्य 31 दिनाङ्कं यावत् देशः नक्सलवादात् सम्पूर्णतः विमुक्तः भविष्यति इति। केन्द्रीय गृहमन्त्री अमित शाह स्पष्टीकृतवान् यत् भारतेन घोषितः सिन्धुजलसन्धेः स्थगनस्य निर्णयः स्थायी इति। अथ सन्धिः च एषः सम्प्रति नैव प्रवर्तितः भविष्यति। एतदनु एव असौ साक्षेपं निरूपितवान् यत् पाकिस्तानदेशः एतस्य सन्धिपत्रस्य नियमानाम् उल्लङ्घनं कृतवान्। एतदर्थं तस्मै जलापूर्तिः नैव करिष्यते। आङ्ग्लभाषायाः दैनिकवार्तापत्राय प्रदत्ते साक्षात्कारे अमित शाहः अकथयत् यत् सन्धिः एषः न कदापि साम्प्रतं क्रियान्वितः भविष्यति। असौ अग्रे अवदत् यत् एषः सन्धिः भारत-पाकिस्तानदेशयोः मध्ये शान्तिप्रगत्योः उद्देश्येन आरब्धः आसीत्, परम् एतस्य सन्धेः नियमाः खण्डिताः समभवन्। एतदौचित्यमपि सम्पन्नप्रायं जातम्। अवधेयास्पदं यत् पहलगामातङ्क्याक्रमणघटनायाः पश्चात् भारतेन तत्क्षणमेव एषः सिन्धुजलसन्धिः निलम्बितः आसीत्। राजनाथ सिंह अद्य दिल्ल्यां राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः संकलितभाषणानां विंग्स टू आवर होप्स वॉल्यूम 2 आशाओं की उड़ान खंड 2 इत्यनयोः पुस्तकयोः विमोचनं कुर्यात्। समारोहे तस्मिन् केन्द्रीय मन्त्री अश्विनी वैष्णवः अपि अथ केन्द्रीय राज्यमन्त्री डॉ एल मुरुगन इत्यसौ सम्मिलितौ भवतः। अनयोः पुस्तकयोः प्रकाशनं सूचना प्रसारण मन्त्रालयस्य प्रकाशन विभागद्वारा जातमस्ति। ययोः राष्ट्रपतेः पदभारग्रहणानन्तरं तस्याः राष्ट्रपतिवर्यायाः चितानि भाषणानि समाविष्टानि सन्ति। रेलमन्त्रालयेन तावत् अचिरादेव महत्त्वपूर्णः निर्णयः ख्यापितः आसीत्। एतन्निर्णयानुगुणं साम्प्रतं विना आधारप्रमाणीकरणं तत्कालसेवाश्रितां चिटिकां न अर्जयितुं शक्येत। अर्थात् अभिनवस्य निर्णयस्य एतस्य अनुसारेण तत्कालसेवाश्रिता चिटिका आधारप्रमाणीकरणम् अनिवार्यरूपेण अपेक्षेत। एतस्याः प्रक्रियायाः अनुसारं तत्कालसेवाश्रिता चिटिका आधारसङ्ख्यया सह संयुक्ता सती एकवारं प्रेषितया कूटसङ्ख्यया एव वैधताम् अवाप्नुयात्। रेलमन्त्रालयेन ख्यापिते स्वकीये निर्णये तदपि प्रतिपादितमस्ति यत् अध्यन्तर्जालव्यवस्थया सह तत्कालसेवाश्रितायाः चिटिकायाः आधारप्रमाणीकरणपुरस्सरम् अथ एकवारं प्रेषितया कूटसङ्ख्यया एव वैधतावाप्त्या सह अर्जनम् अग्रिममासस्य अर्थात् जुलै मासस्य प्रथमदिनाङ्कतः सम्भवेत्। तावत् समाननियमानुगुणं साधारणव्यवस्थायाः आश्रयणेन अपि एकवारं प्रेषितयाः कूटसङ्ख्यायाः एव वैधतावाप्त्या सह तत्कालसेवाश्रितचिटिकासमर्जनम् अग्रिममासस्य अर्थात् जुलै मासस्य 15 दिनाङ्कतः सम्भवं स्यात् इति। भारतीय वायुसेनायां सेवारतः अधिकारी शुभांशु शुक्लः भारतीयान्तरिक्षानुसन्धानसङ्घटनस्य सर्वतः नवीनः अन्तरिक्षयात्री एक्सिओम् मिशन् इत्येतस्य विशेषाभियानस्य अन्ताराष्ट्रीयदले सम्मिलितः स्यात् इति सर्वैः विदितमेव तथ्यम्। परं पुनः एक्सिओम् 4 इत्येतस्य अभियानस्य स्थगनं जायते इत्यपि अवधेयम्। ध्यातव्यमस्ति यत् जून मासस्य 19 दिनाङ्के अभियानमेतत् प्रवर्तनीयमासीत्। ततः जून मासस्य 22 दिनाङ्के अभियानस्य एतस्य प्रवर्तनम् उद्घुष्टमासीत्। वस्तुतः इतः पूर्वमपि अभियानस्य एतस्य स्थगनं जातमेव इति चिन्तास्पदं न अधिकम् इति निरूपयत् भारतीयान्तरिक्षानुसन्धानसङ्घटनम्। अनतिचिरमेव प्रतिपादितवत् यद् अभियानाय प्रयुज्यमानस्य यानस्य प्रविधिपरा समस्या ज्ञाता। एतत् समस्यानुगुणं च समाधानमपि यथाशीघ्रं जायते। अतः साम्प्रतं यथाशीघ्रम् एक्सिओम् 4 इत्येतस्य अभियानस्य प्रवर्तनपरः दिनाङ्कः समुद्घुष्टः स्यात्।
देशस्य अनेकेषु भागेषु प्रावृट्कालः समायातः प्रायः ऋतुविज्ञानविभागेन मध्यप्रदेश गुजरात राज्यार्थम् अतिवृष्टिपरा रक्तवार्णिकी सञ्चेतना प्रकाशिता। छत्तीसगढ़ राज्यस्य 18 जनपदेभ्यः तावत् पीतवार्णिकी सञ्चेतना प्रकाशिता अस्ति। वस्तुतः उत्तरदिग्वर्ति भारते प्रावृट्सत्रस्य सक्रियत्वं सम्प्रति विशेषतः अनुभूयमानम्। हेडिंग्ले क्रीडाङ्गणे जायमाने तेन्दुलकर एंडरसन इत्याख्यायाः श्रृङ्खलायाः प्रथमे निकषे तृतीयदिनस्य समापनात् परं भारतेन इंग्लैंड दलविरुद्धं 96 धावनाङ्कानाम् अग्रत्वम् अधिगतमस्ति। चतुर्थे दिने अद्य भारतं स्वीयाग्रत्वस्य संवर्धनार्थम् अथ इंग्लैंड दलं न अधिकधावनाङ्कप्रदानार्थं प्रयतेत। इतः पूर्वम् इंग्लैंड दलविरुद्धं कन्दुकक्षेपकस्य जसप्रीत बुमराह इत्यसौ महत्वपूर्ण पञ्चक्रीडकान् बहिष्कृतवान्। अनतिचिरमेव बेंगलुरुनगरस्य एम चन्नास्वामी इत्याख्य क्रीडाङ्गणात् बहिः जातं जनसम्भ्रमक्रमं वीक्ष्य भविष्ये एवंविध घटनाः अवरुद्धुं भारतीय क्रिकेट नियन्त्रणमण्डलेन बृहन् पदक्षेपः विहितः। एतत् पदक्षेपानुगुणं भारतीय क्रिकेट नियन्त्रणमण्डलस्य शीर्षपरिषदः सचिवस्य देवजीत सैकिया इत्येतस्य अध्यक्षतायां त्रिसदस्यीया समितिः केभ्यश्चित् दिवसेभ्यः पूर्वं संघटिता अस्ति। समितिः एषा एतादृशीः घटनाः अवरुद्धुं यथावश्यक दिङ्निर्देशान् निर्माति। एतस्यां हि समित्यां सचिवेन देवजीत सैकिया इत्येतेन सह भारतीय क्रिकेट नियन्त्रणमण्डलस्य उपाध्यक्षः राजीव शुक्लः, कोषाध्यक्षः प्रभतेज सिंह भाटिया इत्यसौ च सम्मिलितौ स्तः। समितिः एषा स्वसङ्घटनदिनाङ्कात् 15 दिनानाम् अभ्यन्तरे सम्बद्धान् यथावश्यक दिङ्निर्देशान् ख्यापयिष्यति। ध्यातव्यमस्ति यत् जून मासस्य चतुर्थे दिनाङ्के RCB इत्येतस्य दलस्य जयात् परं तत्र बेङ्गलुरुनगरस्थिते एम चन्नास्वामी इत्याख्य क्रीडाङ्गणे आयोजिते कार्यक्रमे किं वा क्रीडाङ्गणात् बहिः जाते जनसम्भ्रमे 11 प्रशंसकानां मृत्युः अभवत् तथा 58 संख्याकाः अन्ये व्रणिताः जाताः आसन्। अनतिचिरमेव अन्ताराष्ट्रिय क्रिकेट परिषदा क्रिकेट क्रीडायाः एकदिवसीय संस्करणे नूतन कन्दुकद्वय नवविधानाय अथ कंकशन सब्स्टिट्यूट प्रोटोकॉल इत्याख्याय क्रीडक संघट्टगत प्रतिस्थापन विधानाय विशेषानुमतिः प्रदत्ता अस्ति। एते हि नूतनाः नियमाः निकष क्रिकेट क्रीडा संस्करणे जून मासस्य 17 दिनाङ्कतः, एकदिवसीय क्रिकेट क्रीडा संस्करणे जुलै मासस्य 2 दिनाङ्कतः अथ अन्ताराष्ट्रियस्तरीय 20-20 क्रिकेट क्रीडा संस्करणे जुलै मासस्य 10 दिनाङ्कतः प्रवर्तिताः भविष्यन्ति। इति क्रिकेट क्रीडानुरागेभिः विशेषतः अवधातव्यम्। वस्तुतः साम्प्रतं यावत् एकदिवसीय क्रिकेट क्रीडा स्पर्धासु एकस्मिन्नेव पर्याये नूतन कन्दुकद्वयस्य प्रयोगः जायते। परम् अभिनव विधानानुसारेण एकस्मिन् पर्याये 34 कन्दुकक्षेपचक्राणि यावत् उभयपक्षतः नूतन कन्दुकद्वयस्य प्रयोगः तु भवेत्। परं ततः पश्चात् नाम 35 कन्दुकक्षेपचक्रतः 50 कन्दुकक्षेपचक्रं यावत् कन्दुकक्षेपणाय सिद्धं दलं प्रयुक्ते कन्दुकद्वये एकमेव कन्दुकं स्वीकुर्यात् अथ अग्रिमप्रयोगाय उभयपक्षतः तत् प्रयुक्तं भवेत्। सहैव क्रीडकः यदि संघट्टग्रस्ता भवेयुः तत्रापि शिरसि आघातः यदि जायेत तदा तत्क्रीडकस्थाने पूर्वतः विनिर्धारित क्रीडकसूच्यनुगुणमेव कश्चन क्रीडकः क्रीडाङ्गणे आगच्छेत्। अथ अन्ताराष्ट्रिय क्रिकेट परिषदा कन्दुकनिग्रहणनियमे अपि कथञ्चित् परिवर्तनं विहितमस्ति। सम्प्रति सीमारेखातः उत्प्लुत्य बहिः गत्वा ततः पुनः सीमारेखायाः अन्तः प्रविश्य च कन्दुकस्य वायोः निग्रहणं नानुमतं भवेत्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।